ॐ श्री गणेशाय नमः। अथ श्री महामृत्युञ्जय स्तोत्रम् विनियोगः। ॐ अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलेश्वर प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्नि विलोचनं स्मितमुखं पद्मद्वयान्त स्थितं मुद्रापाशमृगाक्षसत्रविलस्तपाणिं हिमांशुप्रभम् कोटिन्दुप्रगलत्सुधाप्लुततमं हारिदिभूषोज्ज्वलम् कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्ग नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
शिवसेनां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्छ वत्सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगे पीडितं कर्मबन्धनैः। तावत्सवद्गतः प्राणस्त्वविचेतोऽहं सदा मृड इति विज्ञापये देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। अथ श्री कपालीश्वर अष्टकम्। कपालिनामधेयकं कलापिपूरिधीश्वरं कलाधरार्धशेखरं करेन्द्रचर्मभूषितं कृपारसात्रलोचनं कुलाचलप्रपूजितं कुबेरमित्रमूर्जितं गणेशपूजितं भजे। भजे भुजङ्गभूषणं भवाब्धिभीतिभञ्जनं भवोद्भवं भयापहं सुखप्रदं सुरेश्वरं रविन्दुवहिनीलोचनं प्रमाधवार्चितं वरं ह्युमाधवं सुमाधवी सुभूषितं महागुरुं गुरुं गिरीन्द्रधन्विनं गुहप्रियं गुहाशयं गिरिप्रियं नगप्रिया समन्वितं वरप्रदं सुरप्रियं रविप्रभं सुरेन्द्रपूजितं प्रभं नरेन्द्रपीठदायकं नमाम्यहं महेश्वरम्। महेश्वरं सुरेश्वरं धनेश्वरप्रियेश्वरं वनेश्वरं विशुद्धचित्तवासिनं परात्परं प्रमत्तवेषधारिणं प्रकृष्टचित्स्वरूपिणं विरुद्धकर्मकारिणं सुशिक्षकं स्मराम्यहम्। स्मराम्यहं स्मरान्तकं मुरारिसेवताङ्घ्रिकं परारिनाशनक्षमं पुरारिरूपिणं शुभम् स्फुरत्सहस्रभानुतुल्यतेजसं महोजसं सुचण्डिकेशपूजितं मृडं समाश्रये सदा। सदा प्रहर्षरूपिणं सतां प्रहर्षवर्षिणं भेदाविनाशकारणप्रमाणगोचरं परं मुदा प्रवर्तनर्तनं जगत्पवित्रकीर्तनं निदानमेकमद्भुतं नितान्तमाश्रये हयम्। अहं ममादिदूषणं महेन्द्ररत्नभूषणं महावृषेन्द्रवाहनं महेन्द्रभूषणान्वितं वृषाकपिस्वरूपिणं वृषापदार्थधारिणं मृकन्दुसूनुसंस्तुतं हयेभितीदं नमामि तम्। नमामि तं महामतिं नतीष्टदानचक्षणं
नतार्तिभञ्जनोऽथ तं नगेन्द्रवासिनं विभुम् अगेन्द्रजासमन्वितं मृगेन्द्रविक्रमान्वितं खगेन्द्रवाहनप्रियं सुखस्वरूपमव्ययम् सुकल्पकाम्बिकापतिप्रियं त्विदं मनोहरम् सुगूढकाञ्चिरामकृष्णयोगिशिष्यसंस्तुतं महाप्रदोषपुण्यकालकीर्तनाच्छुभप्रदं भजामहे सदा मुदा कपालिमङ्गलाष्टकम् कपालितुष्टिदायकं महापदीप्रपालकम् त्वभीष्टसिद्धिदायकं विशिष्टमङ्गलाष्टकम् पठेत् सकृत्सु भक्तितः कपालिसन्निधौ क्रमात् अवाप्य सर्वमायुरादिमोदते सुमङ्गलम्